श्रीगणेशाय नमः। श्रीसरस्वत्यै नमः। श्रीगुरुचरणकमलेभ्यो नमः। ॐ नमो भगवते वासुदेवाय। श्रीमद्भागवतमहापुराणम् पंचमः स्कन्धः। अथ प्रथमोऽध्यायः। श्रीमद्भागवत महापुराण के पंचम स्कंद में कुल 26 अध्याय है। श्रीमद्भागवत के दशलक्षण के अनुसार यह स्कंद मूलतः स्थान लीला से संबंधित है। यहाँ खगोल और भूगोल का वर्णन है और इसी को ही स्थान कहा गया है। और इस स्कंद में गद्य और पद्य दोनों से संबंध मतलब सम्मिश्रण ऐसा स्कंद है। स्वयंभु मनु पुत्र प्रियव्रत और उनके वंश का यहाँ बृहत्तर ढंग से चरित्रों का वर्णन है। आइए आज से इस पंचम स्कंद को हम मूल ग्रंथ से श्रवण करते हुए आनंद लें। ये पहले अध्याय में स्वयंभु मनुपुत्र प्रियव्रत का चरित्र का वर्णन है। नारद जी से प्रियव्रत को ज्ञान प्राप्ति होना, राज्य का उपभोग करना और अपने सुपुत्र आग्निद्र को उन्होंने राज्य दे करके स्वयं वानप्रस्थ जीवन यापन करते हुए भगवत आराधना उपासना करते हुए अंतिम में वैकुंठ धाम गमन का वर्णन ये पहले अध्याय में किया गया है, मतलब वर्णित है। आइए मूल ग्रंथ से श्रवण करते हैं। राजोवाच प्रियव्रतो भागवत आत्मा राम कथम मुने गृहे आरमत यन्मूलः कर्म बन्धपराभव ननूनं मुक्तसंगानां तादृशानां द्विजर्षभः गृहेष्वभिनिवेशोऽयं पुंसां भवतिमर्हति महतां खलु विप्रर्षे उत्तमा श्लोकपादयो छायानिवृतचित्तानां न कुटुम्बे स्प्रियामते संशयोऽयं महान् ब्रह्मान्दारागारसुतादिशो शक्तस्य यत्सिद्धिरभूत् कृष्णे च मतिरच्युता। श्रीशुक उवाच बाणः मुक्तं भगवतः उत्तमश्लोकस्य श्रीमच्चरणारविन्दमकरन्दरसः आवेशितः चेतसो भागवत परमहंसः दयितकथाहं किञ्चित् अन्तराय विहतां स्वां शिवतमां पदवीं न प्रायेण हिन्वन्ति। यर्हि भावः राजन् स राजपुत्रः प्रियव्रतः परमभागवतो नारदस्य चरणोपसेवयाञ्जसा अवगतः परमार्थः तत्त्वो ब्रह्मक्षत्रेण दीक्षिष्यमाणो अवनितलः परिपालनाय अम्नातः प्रवरः गुणगणैकान्तभाजनतया स्वपित्रो पमन्त्रित भगवती वासुदेवे एवं व्यवधान समाधियोगेन समावेशित सकलकारक क्रियाकलापो नैभ्यनन्द अद्यापि तत् प्रत्याम्नातव्यं तदधिकरणम् आत्मनो अन्यस्माद् असतोऽपि पराभवः अन्वीक्षमाणः। अथः भगवान् आदिदेव एतस्य गुणविसर्गस्य परिब्रह्मणानुध्यायन व्यवसित सकल जगदभिप्राय आत्मयोनि अखिल निगम निज गण परिवेष्टितः स्वभवनाद अवततारः सतत्र तत्र गगनतल उडुपतिरिव विमानावलीभीर अनुपथ अमर परिवृढै अभिपूज्यमानः पथि पथिं च वरुथसः सिद्ध गन्धर्व साध्य चारणः मुनि गणै उपगीयमानो गन्धमादन द्रोणी मा बभाषयन्नुपससरपः
तत्र वा एनं देवर्षि हंसय यानेन पितरं भगवन्तं हिरण्यगर्भ उपलभ्यमानः सह शैवोत्थायार्हणेन सह पिता पुत्राभ्याम् अवहिताञ्जलि उपतस्ते भगवानपि भारतः तदुपनीतार्हण सुक्तवाक्येनातिः तरा मुदित गुणगणावतार सुजयः प्रियव्रत आदिपुरुषस्तं सदयहास बलोकः इति होवाच। श्रीभगवानुवाच निबोधतातेदमृतं ब्रवीमि आसूयतं देवमहर्ष्य प्रमेयम् वयं भवस्ते तत एष महर्षि वहाम सर्वे विवशा यस्य दिष्टं न तस्य कस्य तपसा विद्यया वा न योगवीर्येण मनीषया वा नैवार्थधर्मे परतः स्वतो वा कृतं विहन्तुं तनुभृद् विभूयात् भवाय नाशाय च कर्म कर्तुं शोकाय मोहाय सदा भयाय सुखाय दुःखाय च देहयोग अव्यक्तदृष्टिं जनतां दत्ते यद्वाचितन्त्यं गुणकर्मदामवेषु दुस्तरैर्वत्सभयं सुयोजिता सर्वे वहामो बलिमीश्वराय प्रोता न शिव द्विपदे चतुष्पद ईशाभिसृष्टं हि वरोद्यमेऽहं दुःखं सुखं वा गुणकर्मसङ्गात् आस्थाय तद् यत् अयुङ्क्तनाथ चक्षुष्मतान्धा इव नीयमाना मुक्तो पितावद् बिभ्रियात् स्वदेह आरब्ध स्नान्नभिमानशून्यः यथानुभूतं प्रतियातनिन्द्र किं त्वदन्यदेहाय गुणान्न वृङ्क्ते वयं ब्रह्मतस्य वनेष्वपीशा यतः शास्ते सह षट् सपत्न्या जितेन्द्रिय स्यात् मरतिर्बुधस्य गृहाश्रम किं नु करोत्यवद्यम् यषट् सपत्नान् विजिगीषमाणो गृहेषु निर्विश्य यतेत पूर्वम् अत्येति दुर्गाश्रितौर्जितारिन् क्षीणेषु कामं विचरेद् विपश्चेत् त्वं तब्जनाभाङ्घ्रिसरोजकोश दुर्गाश्रितो निर्जितषट्सपत्न्या भुङ्क्षेह भोगान् पुरुषातिदिष्टान् विमुक्तसङ्गः प्रकृतिं भजस्व। श्रीशुक उवाच इति समाभिहितो महाभागवतो भगवतः त्रिभुवनः गुरो अनुशासनः आत्मनो लघुतया वनतशिरोधरो बाणमिति स्वबहुमान उवाह। भगवानपि मनूनां यथा वद उपकल्पित उपचितिः प्रियव्रतः नारदयोरभिषम अभिसमीक्षमाणयो आत्मः समवस्थानः अवाङ्मनसं क्षयमव्यहृतं प्रवर्तयन्नगमत् मनुरपि परेणैवं प्रतिसन्दितमनोरथः सुरर्षिवरानुमतेनात्मज अखिलधरामण्डलस्थितः गुप्तया स्थाप्य स्वयमतिविषमविषयः विषजलाशयाशयाः उपरराम इति अभावः स जगतीपतिः ईश्वरेक्षयादि निवेशितकर्माधिकारो अखिलः जगद् वन्द्यध्वंसनपरानुभावस्य भगवतादिपुरुषस्याङ्घ्रि युगल अनवरतः ध्यानानुभावेन परिरन्दितकषायः शयो अवदातोऽपि मानवर्धनो महतां महितलनुशशास। अथ च दुहितरं प्रजापतिर्विश्वकर्मण उपयेमे बार्हिस्मति नाम तस्यामोहभाव आत्मजानात्म समानशीलगुणकर्मरूपवीर्योदारान्
दशः भावयां बभूवः कन्या च यवीयसीं ऊर्जस्वती नाम आग्निद्रेष्व इदमजिह्वा यज्ञबाहो महावीर हिरण्यरेतो धृतपृष्ठः शवनमेधातिथिर्वीतिहोत्र कवयः इति सर्वम् एवाग्निनामानः एतेषां कविर्महावीर शवन इति त्रयः आसन्न उर्दरितस्तः आत्मः विद्यायाम् अर्भभावदारभ्यः कृतपरिचयाः पारमहंसमेवाश्रमः अभजन् तस्मान्नुह वा उपशमशीला परमर्षयः सकलः जीवनीकयायः सकलजीवनीकायावासस्य भगवतो वासुदेवस्य भीतानां शरणभूतस्य श्रीमच्चरणारविन्दा विरतः स्मरणः विगलितः परमभक्तियोगानुभावेन परिभावितान्तः हृदयादिः गते भगवते सर्वेषां भूतानामात्मभूते प्रत्यगात् मन्ये आत्मनः तदात्म्यः अविशेषेण समीयुः अन्यास्यामपि जायायां त्रयः पुत्रः आसन् उत्तमः तामसो रैवत इति मन्वन्तराधिपतयः एवम् उपशम यानेषु स्वतनयेष्वथः जगतीपतिः जगतिरर्बुद्यान् एकादशः परिवत्सराणाम् अव्याहत अखिलपुरुषकारः सार संवृतदोर्दण्ड युगला पीडितः मौर्वीं गुणस्तनीतः वीरमितः धर्म प्रतिपक्षो बार्हिष्मन्त्यः सानुदिनम् एदमानः प्रमोदप्रसरणः योषिण्यः व्रीणा प्रमोषितः सावलोकरुचिरः क्षेल्वादिभिः पराभूयमान विवेक इवानव बुध्यमान इव महामनः बुभुजे यावद् अवभाषयति शूरगिरि अनुपरिक्रामान् भगवान् आदित्यो वसुधातलमेधैर्नैव प्रतः पत्यर्देनः वञ्छादयति तदा हि भगवद उपासनोपचितः अति पुरुषः प्रभाव स्तदनभिनन्दन् समजवेन रथेन ज्योतिर्मयेन रजनीमपि दिनं करिष्यामीति सप्त कृत्वा स्तराणि मनोफर्यक्रामद द्वितीय इव पतङ्गः एवा ऊह तदरथचरणे चरणनेमीकृत परिखातास्ते सप्त सिन्धवः आसन् यत एव कृतः सप्त भुवो दीपाः जम्बूप्लक्षः शाल्मली कुश क्रौञ्च शाक पुष्कर संज्ञास्तेषां परिमाणं पूर्वास्मात् उत्तर उत्तरो यथासङ्ख्यं द्विगुणमानेन बहिः समन्तत उपक्लिप्ताः क्षीरोदेक्षु रसोदः सुरोदः घृतोदः क्षीरोदधि मण्डोदः शुद्धोदः सप्त जलदयः सप्तदीपपरिखाः इवाभ्यन्तरदीपसमाना एकैकस्येन यथानुपूर्वं सप्तस्वपि बहिर्दीपेषु पृथक् परितः उपकल्पितास्तेषु जम्वादिषु बर्हिष्मति पति अनुव्रतानात्मा जानाग्निन्द्रिः इदमजिह्वा यज्ञबाहु हिरण्यरेतो घृतपृष्ठः मेधातिथिर्वीतिहोत्र संज्ञान् यथा सांख्ये नैकैकस्मिन् एकः एवाधिपतिः विदधे दुहितरं चोर्जस्वतीं नामोशनसे प्रयक्षद यस्मात् आसीद् देवयानी नाम काव्यसुता नैवं विदः पुरुषकारौरुक्रमस्य पुंसां तदङ्घ्रिरजसाजितषड्गुणानां चित्रं विदुरविगतः
सकृदादद्वीत यन्नामधीयदुना जहाति बन्धम् शैवम् अपरिमितः बलपराक्रम एकदा तु देवर्षि चरणानुशया नानुपतीतः गुणविसर्ग संसर्गेण निवृत्तः इवात्मनं मन्यमान आत्मनिर्वेद इदमाह अहो असाध्वानुष्ठितं यदा निवेशितो इन्द्रियैर् अविद्यारचितः विषम विषयान्धकूपे तदलमल आमोष्यः वनितायाः विनोदमृगं मां दिग्दिगैतिः गर्ययाञ्चकार परदेवता प्रसादादिगतात्म प्रत्यबमर्षेणानो प्रवृत्तिभ्यः पुत्रेभ्यः इमां यथादायं विभज्य भुक्तभोगां च महिषीं मृत्तकमिव सह महाविभूतिः अपहाय स्वयं निहित निर्वेदो हृदि गृहीत हरिविहारानो भावो भगवतो नारदस्य पदवीं पुनरेवानुशसार तस्य वा इति श्लोकाः प्रियव्रत कृतं कर्म को नो कुर्याद्विनेश्वरं यो नेमि निम्नैकरोक्षायां ज्ञान सप्तवारिधैन् भूसंस्थानं कृतं येन शरद्गिरिवनादिभिः सीमा च भूतनिवृत्तैर्दीपे दीपे विभागश भौमं दिव्यं मानुषं च महीत्वं कर्मयोगजं यश्चक्रे निरयोप्यम्यं पुरुषानुजनः प्रियः। जय जय श्रीमद्भागवते महापुराणे पार्श्वनाथ संहितायां पंचमस्कन्धे प्रियव्रतः विजये नाम प्रथमोऽध्यायः। कृष्णाय वासुदेवाय हरये परमात्मने प्रणतः क्लेशनाशाय गोविन्दाय नमो नमः। अथ द्वितीयोऽध्यायः। श्रीशुक उवाच। ये दूसरे अध्याय में प्रियव्रत पुत्र आग्निद्र इनका चरित्र का वर्णन है और पूर्वचिति अप्सरा से इन्होंने विवाह किया और इनके यहाँ 9 पुत्रों का जन्म हुआ, ऐसा वर्णन है। आइए आग्निद्र चरित्र की हम मूल ग्रंथ से श्रवण करते हैं। एवं पितरे संप्रवृत्ते तदनुशासने वर्तमान आग्निद्रो जम्मोदीपौकसः प्रजाौरसवर्धमावेक्षमाणः पर्यगोपायत स च कदाचित् पितृलोककाम सुरवरवनितः क्रीणाचलद्रोण्यां भगवन्तं विश्वसृजां पति मावृत परिचर्योपकरणः आत्मौकाग्रेण तपस्याभ्याराधयां बभूवः तदुपलभ्य भगवानादिपुरुषः सदशिः गायन्ति पूर्वचित्तं नाम अप्सरः अप्सरसः अभिपायामासः साचः तदाश्रमोपवनः अतिरमणीयं बिभीद निबिड बीटपनिकरः संश्लिष्ट पूरट लतारुणस्थल विहंगव मिथुनैः प्रोच्यमान श्रुतिभिः प्रतिबोध्यमान सलिलः कूट कारण्डवः कलहंसादिभिर्विचित्रः कूपः कूजितामल जलाशयः कमलाकरः उपबभ्राम तस्याः सुललितगमनपदविन्यास गतिविलासयाः चानुपदं खणायमाना रुचिरः चरणाभरणः श्वान उपाकर्ण्यं नरदेवकुमार समाधियोगेन मिलित नयन नलिनः मुकुलयुगल मिषद विकचय्यः व्यचष्टः तामेवा विदुरे मधुकरिमिवः सुमनसः उपजिघ्रन्ति दिवीज मनोज मनोनयनादह्लादः उगैर्गतिर्विहार वृणा विनयावलोकः सुस्वराक्षरः वय
वैर्मनसि नृणां कुसुमायुधश्वः विदधतिं विवरं निजमुख विगलितः मृतः सबसहास भाषणः मोद मदान्द मधुकर निकरो परोदेन द्रुतपदविन्यासेन बल्गुस्पन्दन स्तनकलशकबरः भाररसानां देवीं तदवलोके बलोकनेन बिवृतावसरस्य भगवतो मकरध्वजस्य वश उपनीतो जडवद इति होवाच। का त्वं चिकीर्षसि च किं मुनिवरीयशैले मायासि कापि भगवत परदेवताया विद्ये विभर्षि धनुषि सुहृदात्मनोऽर्थे किं वा मृगान् मृगयसे विपिने प्रमतान् बाणाभिमो भगवता पत्रो शान्ता उपङ्खरुचिराः बतितिग्मदन्तो कस्मै वंक्षसि वने विचरन्न विद्म क्षेमायनो जडधियां तव विक्रमोऽस्तु। शिष्या इमे भगवतः परितः पठन्ति गायन्ति श्यामसरहस्य अजस्रमीशम् युष्मा शिखा विलुलितः सुमनो विवृष्टि सर्वे वृजन्त ऋषिगणा इव वेदशाखा वाचं परं चरणपञ्चररति तिरीणां ब्रह्मन् रूपमुखरां शृणुमामतोभ्यं लब्धा कदम्बरुचिराङ्कट् विटङ्कबिम्बे यस्यामलातप हृदि क्वच वल्कलं ते किं संभृतं रुचिरयोर्द्विजशृङ्गयोस्ते मध्ये कृशो वहसि यत्र दृशि श्रिता मे पङ्कोरुणः सुरभिरात्मविषाणयिद्रेकियेनाश्रमं शुभगमे सुरवीकरोषि लोकं प्रदर्शय सुरेत्तमतावकं मे यत्रात्यहीत्य उरसा वयवावपूर्वे अस्मद्विदस्य मन उन्नयनो विवरति बहुवद्भुतं सरसराससुधादिवक्त्रे कावात्मवृत्ति रदनाद्दविरङ्गवाति विष्णुकलास्य निमिषोन्मकरो च कर्णौ उद्विग्नमीनयुगलं द्विजपङ्क्ति शोची आसन्नभृङ्गनिकरं शरयिन्मुखं ते योऽसौ त्वया करसरोजहता पतङ्गो दीक्षो भ्रमन् भ्रमत जयते क्षणी मे मुक्तं न ते स्मरसि वक्रजटावरोतं कष्टो नीलो हरति लम्पटयेष निबिं रूपं तपोधन तपश्चरतां तपोघ्नम् एतत्तु केन तपसा भवतोपलब्धम् चरतुं तपोर्हसि मया सह मित्रमह्यं किं वा प्रसीदति स वैभवभावनो मे न त्वं त्यजामि दयितं द्विजदेवदत्तं यस्मिन्मनोदृगपि नो न वियाति लग्नं मां चारुशृङ्गर्हसि नेतुमनोव्रतं ते चित्तं यतः प्रतिसरन्तु शिवाशचेभ्यः। श्रीशुक उवाच इति ललनानुनयनहातिः विशारदो ग्राम्य वैदग्ध्ययः परिभाषयः तां विबुधवधूं विबुधमतिरधिसभाजयामासः सा च ततस्तस्यः वीरयूथपतेर्बुद्धिर्शीलरूपभयः श्रियोदार्येण पारिक्षिप्तमनः स्तेन सहायुता
युतः परिवत्सरोपलक्षणं कालं जम्बुदीपपतीनां भौम स्वर्ग भोगान् बुभुजे तस्यामो हवाः आत्माजान् स राजवरः आग्निद्रो नाभिः किं पुरुषः हरिवर्षः इलावृतः रम्यक हिरण्मयः कुरुभद्राश्वः केतुमालः संज्ञान्नवः पुत्रान् जनयत सा श्रुत्वाथ श्रुत्वान् वनुः वत्सरं गृह एवापहाय पूर्वचित्तिं भूयः एवाजं देव उपतस्ते आग्निद्रः सुतास्ते मातु अनुग्रहाद औत्पत्तिः केनैव संहननः बलोपेतः पित्रा विभक्तः आत्मतुल्यनामानि यथाभागं जम्बुदीप वर्षाणि बुभुजुः आग्निद्रो राजा तृप्तः कामनाप्सरः सह एवानुदिनः अधिमन्यमानः तस्याः सलोकतां श्रुतिभिरः वारुन्द्यः यत्र पितरो मादयन्ते सम्परेते पितरी नवभ्रातरो मेरुदुहित्रिः मेरुदेवीं प्रतिरूपा उग्रदृष्टिं लतां रम्यां श्यामां नारीं भद्रां देवः भीतिः मतिसंज्ञां नवोदबहन्। जय जय श्रीमद्भागवते महापुराणे पारशाय संहितायां पंचमस्कन्धे आग्निद्रः वर्णनं नाम द्वितीयोऽध्यायः। कृष्णाय वासुदेवाय हरये परमात्मने प्रणतः क्लेशनाशाय गोविन्दाय नमो नमः। अथ तृतीयोऽध्यायः। तीसरे अध्याय में आग्निद्र पुत्र नाभि का चरित्र का यहाँ पर वर्णन है। नाभि द्वारा संतान प्राप्ति के लिए यज्ञ करना, यज्ञ भगवान उससे प्रकट होना और पुत्र के रूप में उन्हें ऋषभ देव की प्राप्ति होना, ऐसा वर्णन है। आइए मूल ग्रंथ से श्रवण करते हैं। श्री शुक उवाच नाभि अपत्यकामो प्रजायाः मेरुदेव्या भगवन्तं यज्ञपुरुषः अविहितात्मा अयजतः तस्याः भावं श्रद्धया विशुद्धभावेन यतः प्राग्वर्षेषु प्रचरत्सु द्रव्य देश काल मन्त्रत्विग दक्षिणः विधान योगोपपत्त्यः दुरधिगमोऽपि भगवान् भागवत वात्सल्यतया सुप्रतीकः आत्मनः अपराजितं निजजनाभिप्रेतार्थं विदित्सया गृहीतः हृदयो हृदयङ्गं मनोनयनानन्दः न वयबाभिरामाभिश्चकारः अथः तमाविष्कृतः भुजयुगलद्वयं हिरण्यमयं पुरुषविशेषं कपीक्षः कौशेयाम्बरः धर्मुरशिः विलस श्रीवत्स ललामं दरबरबनरुह बनमाला सूर्यः मृतः मणिगदादि विरूपलक्षितं स्फुटः किरणप्रभर मुकुटकुण्डल कटकः कटिसूत्राहारकेयूर नोपराद्यहाङ्गः भूषणः विभूषित ऋत्विक सदस्य गृहपतयो धनः इवोत्तमः धन उपलभ्यः स बहुमानार्हणेनाभ नत शीर्षाणः उपतस्तुः ऋत्विजः ऊचुः अर्हसि मुहो अर्हत मार्हणः अस्माकम् अनुपथानां नमो नमः इत्येतावत्सः दूपः शिक्षितं कोरहति पुमान् प्रकृतिं गुणव्यतिकरः अति अनीशः ईश्वरस्य परस्य प्रकृतिपुरुषयो अर्वाक्त नाभिर्नाम रूपाकृतिभिः रूपनिरूपणं सकलजननिकाय वृजिनः निरसनः शिवतमः प्रवरः गुणगणैकः देशः कथनादृते परिजनानुरागः विरचितः सबलः शब्दसलीलः शीतकिशलयः तुलसीः
का दुर्वाङ्कुरैः अपि संभृतयः सपर्ययः किल परमः परितुष्यति तुष्यसि अथा नयापि न भवतः इज्ययोरुः भारभरयः समुचिता रथः इमिहोपलभामये आत्मन एवानुशवन अञ्जसाभ्यति रेकेणः बोभूयामानाशीष पुरुषार्थस्वरूपस्य किन्तु नाथाशिषः आसनासनानामेतहद अभिसंराधनमात्रं भवितुमर्हति तद् यथा बालीशानां स्वयम् आत्मनः श्रेयः परमविदुषां परमपरम पुरुषः प्रकर्ष करुणायाः स्वमहिमानं चापवर्ग्याख्यः उपकल्पः ईष्यन् स्वयं नापचितः एवेतर बदीहोपलक्षितः अथायमेव बरोहिर्ताहर्तमः यर्हि बर्हिषि राजर्षे वरदर्शभो भवान्निजः पुरुषेक्षणः विषयः आशित असङ्गनिशित ज्ञानान्नलः विदुतः शेषमलानां भवत स्वभावानाम् आत्मरामाणां मुनीनाम् अनवरतः परिगुणितः गुणगण परममङ्गलायनः गुणगणः कथनोषिः अथः कथञ्चित् स्खलनः च्युतपतनः जृम्भणः दुरवस्थानादिषु विवशानां नः स्मरणायः ज्वरमरणादशायामपि सकलकल्मल निरसनानि तव गुणः कृतनामधीयानि वचनः गोचराणि भवन्तो किञ्चायं राजर्षि अपत्यकामः प्रजां भवादृशीम् आशासान ईश्वरः आशिषां स्वर्गम् अपवर्गयोरपि भवन्त उपधावति प्रजायाम् अर्थप्रत्ययोः धनाद विमिवाधनः फलीकरणं को वा ईहति अपराजितो पराजितयः मायया नभः शीतः पदव्यानः वृतः मतिर्विषयः विषः रयानावृतः प्रकृति अनुपासितः महच्चरणः यदुह वावतपः पुनरदब्रः कर्तर्यः समाहूतः स्तत्रार्थः धियां मन्दानां नस्तद्यः देव एलनं देवदेवार्हसि साम्येन सर्वान् प्रतिबोढम् अविदुषां प्रतिबोढुं विदुषाम् इति निगदेनाभिष्टूयमानो भगवान् अनिमिषः ऋषभो वर्षधराः विबन्दितः चरणः सदयामिदमाह श्रीभगवानुवाच अहो बताहं ऋषयो भवद्भिर् अवितथ गिर्भिर्बरः मुशला बरं सुलभ अभियाचितो यदमुष्यात् मजो मयः सदृशो भूयादिति ममाहमेवाभिरूपः कैवल्यादथापि ब्रह्मवादो न मृषा भवितुमर्हति मामैव हि मुखं यद द्विजदेवकूलं तत आग्निद्रेयम् अंशकलयावतारिष्याम्यात्मः तुल्य अनुपलभमानः श्रीशुक उवाच इति निशामयन्त्यः मेरुदेव्याः पतिम्भिधायान्तर्ददे भगवान् बर्हिषि तस्मिन्नेव विष्णुदत्त भगवान् परमर्षिभिः प्रसादितो नाभे प्रियचिकीर्षयः तदवरोधायनेः मेरुदेव्यां धर्मा दर्शयतुः कामो वातरसनानां श्रमणानां ऋषीणाम् ऊर्ध्वमन्थीनां शुक्लयः तनुवा बततारः
जय जय श्रीमद्भागवते महापुराणे पार्श्व संहितायां पंचमस्कन्धे नाभीचरिते ऋषभावतारो नाम तृतीयोऽध्यायः। कृष्णाय वासुदेवाय हरये परमात्मने प्रणतः क्लेशनाशाय गोविन्दाय नमो नमः। अथ चतुर्थोऽध्यायः। श्रीशुक उवाच। ये चौथे अध्याय में ऋषभ देव के द्वारा अजनाभ वर्ष, जिसको भारत वर्ष बाद में कहा गया है, और इस भारतवर्ष का राज्य शासन करना, इंद्रपुत्री जयंती से इन्हें विवाह करना और इनके यहाँ 100 पुत्रों का जन्म का ऐसा वर्णन है। आइए मूल ग्रंथ से श्रवण करते हैं। श्री शुक उवाच। अथः तमोपत्यै बाभिवज्यमानः भगवल्लक्षणं साम्योपशम वैराग्यश्वर्य महाविभूतिः अनुदीनः ईधमानानुभावं प्रकृतयः प्रजा ब्राह्मणाः देवताश्चा बनितलः समबनायातितरां जगृदुः तस्याः वाइथं वर्ष्मणः वर्यसः व्रियश्लोकेन चौजसाः बलेन श्रिया यशसा वीर्यशौर्याभ्यं च पितः ऋषभः इतीदं नाम चकार। तस्यः इन्द्रः स्वर्धमानो भगवान् वर्षेण बवर्षः तदवदार्यः भगवान् ऋषभदेवो योगेश्वरः प्रहस्यात्मा योगमाययाः स्ववर्षः अजनाभं नामाभ्यवर्षयत्। वर्षत नाभीस्तो यथा विलसितं सुप्रजस्त्वाम् अवरुध्यातिः प्रमोदः भरः विह्वलो गदगदाक्षरयः गिरः स्वैरं गृहीत नरलोकः साधर्मं भगवन्तं पुराणपुरुषं माया विलसितः मतिर्वत्स तातीतिः सानुरागः उपलालयन् परां निवृत्तिः उपगतः विदितानुरागः मापौरो पौरप्रकृतिः जनपदो राजा नाभि आत्मजं समयसेतु रक्षायाः अभिषिञ्चः ब्राह्मणेषुपनिधाय सह मेरुदेव्यः विशालायाः प्रसन्ननिपुणेन तपसः समाधियोगेन नरनारायणाख्यं भगवन्तं वासुदेवः उपासीनः कालेन तन्महिमान अवाप। यस्याः पाण्डवेय श्लोकाम् उदाहरन्ति को नो तत्कर्म राजर्षे नाभे अन्वाचरित पुमान् अपत्या अगमाद्यस्य हरिशुद्धेन कर्मणा ब्रह्मण्योऽन्यः कुतो नाभिर्विप्रा मङ्गलपूजिता यस्य ब्रह्म बर्हिषि यज्ञेशं दर्शया इम्माः सुरोजसाः। अथः भगवान् ऋषभदेवः स्ववर्ष कर्मक्षेत्रः अनुमन्यमानः प्रदर्शित गुरुकुलावासो लब्धवर्हिर्गुरुभिः अनुज्ञातो गृहमेदीनां धर्मा अनुशिष्यमाणो जयन्त्यादिः इन्द्रदत्तयः उभय लक्ष्मण लक्षणं कर्म साम्नायाम्नः त अभियुज्यान्नात्मा आत्मजानहम् आत्मसमानानां शतं जनयामासः। येषां खलु महायोगी भरतो ज्येष्ठः श्रेष्ठः गुण आसीन् एनेदं वर्षं भारतमिति व्यपदिशन्ति। तमनो कुशावर्त इलावर्तो ब्रह्मवर्तो मलयः केतुभद्रासनो इन्द्रस्पृक् विदर्भः कीकटः इति नवतिः प्रधानः। कबीर्हरि अंतरिक्ष प्रबुद्ध पिप्पलायनः आविर्होत्रो तद्रुमील चमास करभाजनः इति भागवत धर्मदर्शनः नवः महाभागवतः स्तेषां सुचरितं भगवन्महिमोपबृंहितं वसुदेवा नारद संवादः उपसमयान उपरिष्टाद् वर्णयिष्यामः। यवियांसः एकाशीतिर्जायन्तेयाः पितुरा आदेशकराः महाशालीनः महाश्रोत्रियः यज्ञशीलाः कर्मविशुद्धः ब्राह्मणः बभूवुः। भगवान् ऋषभः संज्ञम् आत्मतत्त्वं स्वयं नित्यनिवृत्तानर्थपरम्पराः
केवलानन्दानुभवः ईश्वरः एव विपरीतः बत कर्मण्यारभामाणः कालेनानुगतं धर्मः आचरेणोपशिक्षयन्तः अन्तः द्विधां समः उपशान्तो मैत्रः कारुणिको धर्मार्थ यशः प्रजानान्दामृतः वरुदेन गृहेषु लोकं नियमयत् यद यत् शीर्षण्यः चरितं तत्तदनुवर्तते लोकः यद्यपि स्वविदितं सकलधर्मः ब्राह्मं गुह्यं ब्राह्मणे दर्शिता मार्गेण समाधिभिरुपायैर्जनता अनुशशासः द्रव्यदेशकालवयः श्रद्धात्विग्भिर्विधिदेशोपचितैः सर्वैरपि क्रतुर्भिर्यथोपदेशं शतकृत्वम् ईयाज भगवतर्षः भेणः परिरक्ष्यमाणः एतस्मिन् वर्षे न कश्चनः पुरुषो वाञ्छयत्यः विद्यमान इवात्मनोऽन्यस्मात् कथञ्चनः किमपि करिचिद् अवेक्षते भरतयनुः शबनं विजृम्भितस्नेहातिशय अन्तरेण स कदाचित् अटमानो भगवान् ऋषभो ब्रह्मावर्तगतो ब्रह्मर्षि प्रवरसभायां प्रजानां निशामयन्तीनाम् आत्मजान्विहितात्मनः प्रश्रयः प्रणयः वरः सुयन्त्रितानोऽप्य उपशिक्षयन् नीतिः होवाचः। जय जय श्रीमद्भागवते महापुराणे पार्श्वनाथ संहितायां पंचमस्कन्धे चतुर्थोऽध्यायः। कृष्णाय वासुदेवाय हरये परमात्मने प्रणतः क्लेशनाशाय गोविन्दाय नमो नमः। अथ पंचमोऽध्यायः। ये पांचवें अध्याय में ब्रह्मावर्त क्षेत्र में ऋषभदेव द्वारा अपने पुत्रों को दिव्य ज्ञानोपदेश का वर्णन है और स्वयं अवधूत परमहंस वृत्ति धारण करने का भी वर्णन है। ऐसा दिव्यतम प्रसंग है। आइए मूल ग्रंथ से श्रवण करते हुए आनंद ले। ऋषभ उवाच नायं देहो देहवाजां नृलोके कष्टान् कामान् अर्हते बिडभुजां मे तपो दिव्यं पुत्रकायेन सत्वं शुद्धे यस्माद् ब्रह्मसौख्यं तदन्तं महत्सेवां द्वारमाहुर्विमुक्तेस्तमो द्वारं योषितां सङ्गिसङ्गं महान्तस्ते समचित्ता प्रसन्दा विमन्यवसो हृदशादवो ये एवा महिषे कृतसौहृदार्था जनेषु देहाम्बरवार्तिकेषु गृहेषु जायात्मजरातिमत्सो न प्रीतियुक्ता यावदर्थाः लोके नूनं प्रमत्तः कुरुते विकर्म यदिन्द्रियप्रीतय आपृणोति न साधु मन्ये यतात्मनोऽयम् असन्नपि क्लेशद आसदेय पराभवास्तावदबोधजातो यावन्न जिज्ञासत आत्मतत्त्वं यावत् क्रियास्तावदिदं नो वै कर्मात्मकं येन शरीरबन्ध एवं मनाकर्मवशं प्रयुङ्क्ते अविद्ययात्मन्युपदीयमाने प्रीतिर्न यावन्महि वासुदेवेन मोच्यते देहयोगेन तावत् यदा न पश्यन्तथ यथा गुणोऽहम् स्वार्थे प्रमत्त सहसा विपश्चित् गतस्मृतिर्विन्दति तत्र तापासाद्यमैथुन्यमगारमज्ञः पुंसः स्त्रिया मिथुनभावमेतं तयोर्मिथं हृदयग्रन्थिमावो अतो गृहक्षेत क्षेत्रसुताप्तवित्तैर्जनस्य मोहाय अहं ममेति यदा मनोहृदयग्रन्थिरस्य कर्मानुबद्धो दृढाश्लसेत्थित तदा जनः सम्परिवर्तते स्मदमुक्तः परं यात्यतिहाय वेतुम् अंशे गुरो मयि भक्त्यानुवृत्त्या
वितृष्णया द्वन्द्वतितिक्षया च सर्वत्र जन्तुर्व्यसनावगत्या जिज्ञासया तपस्येहा निवृत्त्या मतकर्मभिर्मतकथया च नित्यं मद्देवसङ्गा गुणकीर्तनां मे नैर्वीरसाम्योपशमेन पुत्रा जिहासया देहगिहात्मबुद्धे अध्यात्मयोगेन विविक्तसेवया प्राणेन्द्रियात्मा विजयेन सध्रयक सत्श्रद्धया ब्रह्मचर्येण शाश्वत सम्प्रमादेन यमेन वाचम् सर्वत्र मदभावविचक्षणेन ज्ञानेन विज्ञानविराजितेन योगेन धृत्युद्यमसत्त्वयुक्तो लिङ्गं व्यपोहित कुशलोऽहमाख्यं कर्माशयं हृदयग्रन्थिबन्धम् अविद्यया सादितं प्रमत्त अनेन योगेन यथोपदेशं सम्यग् व्यपोह्यो परमेत योगात् पुत्रां स शिष्यां च नृपो गुरुर्वा मल्लोककामो मदनुग्रहार्थ इत्थं विमन्यो अनुशिष्य दात्तज्ञान योजयेत कर्मसु कर्ममूढान् कं योजयन्मनुजोऽर्थलभेत निपातयन्नष्टदृशं हि गर्ते लोकः स्वयं श्रेयसि नष्टदृष्टियोऽर्थान् समीहेत निकामकाम अन्योन्यवैरः सुखलेशहेतो अनन्तदुःखं च न वेदमूढः कस्तं स्वयं तदभिज्ञयज्ञो विपस्थित अविद्यया मन्तरे वर्तमानम् दृष्ट्वा पुनस्तं सगृणः कुबुद्धि प्रयोजयेद्युत्पथगं यथान्दं गुरुर्न स्यात् स्वजनो न स्यात् पिता न स्यात् जननी न स्यात् दैवं न तत् स्यान्न पतिश्च स्यात् न मोचयेद्य समुपेतमृत्युम् इदं शरीरं मम दुर्विभाव्यं सत्वं हि मे हृदयं यत्र धर्म पृष्ठे कृतो मे यदधर्माराद अतो हि मां ऋषभं प्राहुरार्या तस्माद्भवन्तो हृदयेन जाता सर्वे महीयां स ममुं सनावम् अक्लिष्टबुद्ध्याः भरतं भजध्वं शुश्रूषणं तद् भरणं प्रजानां भूतेषु विरुद्भ्यः उदोत्तमाये सरीसृपास्तेषु सबोधनिष्ठा ततो मनुष्या प्रमथा ततोऽपि गन्धर्वसिद्धा विबुधानुगाये देवासुरेभ्यो मघवत प्रधाना दक्षादयो ब्रह्मसुतास्तु तेषां भवः परशोथ विरञ्चि वीर्य मतपरोऽहं द्विजदेवदेव न ब्राह्मणे स्थूलये भूतमन्यत पश्यामि विप्रा किमत परं तो यस्मिन् ऋभिः प्रहुत श्रद्धयाः अश्नामि कामं न तथाग्निहोत्रे धृता तनुरुशति मे पुराणी येनेह सत्वं परमं भवेत्रं समोदम सत्य अनुग्रह स तपस्तितिक्षानुभवश्च यत्र मत्तोऽप्यनन्तात् परतः परस्मात् स्वर्गापवर्गाधिपतिर्न किञ्चित् येषां किमो स्यादितरेण तेषा किञ्चनानां मयि भक्तिभाजां सर्वाणि मद्धिष्णय तया भवद्भिश्चराणि भूतानि सुता ध्रुवाणि सम्भावि तव्यानि पदे पदे वो विविक्तदृग्भिस्तदुहारहणं मे मनोवचः दृक्करणी हितस्य साक्षात्कृतं मे परिबर्हणं हि विना पुमान्येन महाविमोहात् कृतान्तपाशान्न विमोक्तुमीशेत्। श्रीशुक उवाच एवं अनुशास्यात्मजान् स्वयं अनुशिष्टान्नपि हि लोकान् अनुशासनार्थं महानुभावः परम सुहृद भगवान् ऋषभः पदेश उपशमशीला
नाम उपरतः कर्माणां महामुनीनां भक्तिज्ञानवैराग्यलक्षणं पारमहंस्यः धर्म उपशिच्यमाणः स्वतनयः सत ज्येष्ठं परमभागवतं भगवज्जनः परायणं भरतं धरणिपालनायः विसिञ्चः स्वयं भवनः इवो वरीतः शरीरः मात्र परिग्रह उन्मत्त इव गगनपरिधानः प्रकीर्णकेशः आत्मन्यो रोपिताः हवनीयो ब्रह्मः वरतात् प्रब्रब्राजः जडान्धमुखबधिरः पिशाचोन्मादः कः बदबधूतः अवधूतवेषो अभिभाष्यमाणोऽपि जनानां गृहीतमौनव्रतः तूष्णीं बभूव तत्र तत्र पुरग्राम करखेटबाटखरबटः शिबिरव्रजः घोषः सारथः गिरिवनाश्रमादीष्वनुः पथः अवनिः चराप सदैः परिभूयमानो मक्षिकाभिरिव वनगज तरजनताडनः मेहनष्ठिः वनः ग्राव सकृद्रजः प्रक्षेपपूतिबात दुरुक्तैः स्तदविगणयन् एवासत् संस्थान एतस्मिन् देहोपलक्षणे सदपदेशः उभयानो भवः स्वरूपेण स्वमहिमा वास्थानेन समारोपिताहम् अभिमान त्वादविखण्डितः मनः पृथिवीम् एकचरः परिबभ्रामः अतिसुकुमारकरः चरणोरः स्थलः विपुलः बाह्यः सगलवदनाद्यः वयः विन्यासः प्रकृतिसुन्दर स्वभावहासः सुमुखो नवनलिनदलया मानशिशिर तारारुणायतनयनरुचिरः सदृश सुभग कपोलकर्ण कण्ठनाशो विगुणः स्मितः वदनः महोत्सवेन पुरवनितानः मनसि कुसुमशरासनः उपदधानः परागबलम्बमानकुटिलजटिलः कपीशः केशभूरिभारो अवधूतः मलिनः निजशरीरेण ग्रहगृहीत इवादृश्यतः यर्हि भावः स भगवान् लोकमिमं योगस्याद्यः प्रतीप इवाक्षक्षणः तत्प्रतिक्रिया कर्म विवित्सितः मितिः व्रत आजगरः आस्थितः शयानः एवास्नातिः पिबतिः खादत्यः हमेहेति हदतिः स्मः चेष्टमान उच्चरितः आदिग्धो देशः तस्याः यः पुरीशशुरभिसौगन्ध्या वायुस्तं देशं दशयोजनं समन्ताशुरभिं चकारः एवं गोमृगकाकः चर्ययाः व्रजां तिष्ठान् आसीनः शयान काकमृग गोचरितः पिबति खादत्यः मेहेति स्म इति नानायोगचर्याः चरणो भगवान् कैवल्यपतिर्ऋषभो अविरतः परम महानन्दानुभवः आत्मनि सर्वेषां भूतानाम् आत्मभूते भगवती वासुदेव आत्मनो व्यवधानान्तरोदरः भावेन सिद्ध समस्तार्था परिपूर्णो योगैश्वर्याणि बह्या यशः मनोजवान्तर्धान परकाय प्रवेश दूरग्रहणादिनि यदृक्षयोपगतानि नाञ्जसा नृपः हृदये नाभ्यनन्दत। जय जय श्रीमद्भागवते महापुराणे पारशाय संहितायां पंचमस्कन्धे ऋषभदेवः अनुचरितो नाम पंचमोऽध्यायः। कृष्णाय वासुदेवाय हरये परमात्मने प्रणतः क्लेशनाशाय गोविन्दाय नमो नमः। ॐ नमो भगवते वासुदेवाय।